उच्चारो मनसा स्थान ध्यानवर्ण कल्प प्रकल्पना तत्र सिद्धनाथ इति श्री सिद्धनाथः मतान्तरे सिद्धनाथः आदिशंकराचार्याणाम् अपि दीक्षा नाम आसीत् सिद्ध स्वतन्त्रानन्दनाथ इति आदिशंकराचार्यवर्याणां दीक्षा विधानम् आसीत् यतोहि तत्र लिखितं पद्मपादाचार्याः शंकराचार्यवर्याणामेव शिष्याः आसन् न वा रामचंद्र महाभाग असन्नेव तस्य का विचिकित्सा एवं तैरेव लिखितं स्वकीये भुवनेश्वरी स्तोत्रे श्री सिद्धनाथ परनाथ श्री सिद्धनाथ परनामधेय श्री शंभुनाथो भुवनैकनाथः तस्य प्रसादा सुलभागम श्री पृथ्वीधर स्तोत्रविदंचकार अन्यत्रापि प्रोक्तं श्री सिद्धनाथ भवतो भुवनैक भरतो भाषा परापरमयि निगमान्तरस्था तत्र सिद्धनाथ इति पदेन आद्यशंकराचार्याणाम् एव तावत् ग्रहणं भवति यतोहि पद्मपादाचार्यवर्या एतेषामेव अन्तेवासिनः आसन् सिद्धनाथ इति सिद्धनाथ पादैरुक्तम् उच्चारो मनसा स्थान ध्यानवर्ण प्रकल्पना मनसा मानसैव वैगै उपांशु इति वयो व्यावर्तनपूर्वकं मानसैरेव यत् क्रियते उच्चारः नाम अत्र प्रोक्तं तन्त्रसार इत्यादौ मूलकन्दनाभिः हृदय कंठतालु भ्रूमध्य ललाट ब्रह्मरंध्र सहस्रार द्वादशान्तपर्यन्तं प्राणस्य यः चारः उपरि चरणं भवति उद्गतिर्भवति उपरि गमनं तस्य नाम उच्चारः तत्र मनसा एव स्थान ध्यान वर्णानां प्रकल्पना भवति तत्र स्थान ध्यान किम् स्थान ध्यानं भवति यथा ये भवतां मंत्रे वाञ्छाकल्पलता मंत्रे ककारादिवर्णानां स्थानानि सन्ति तो ककार एकारयोर्भवति मूलाधारः उकार ईकार लकारयोर्भवति स्वाधिष्ठानम् हि हृल्लेखायाः भवति नाभौ असग इति तृतीयानां भवति अनाहते हल इत्यस्य भवति कंठे ह्रीम् इत्यस्य भवति हृल्लेखायाः भ्रूमध्ये सगल इत्यस्य भ्रूमध्यम् आरभ्य सहस्रारपर्यन्तं तदनन्तरं इति भवति स्थान ध्यान वर्णकल्पना तो तत्र ककारादिवर्णानां यथा ध्यानं यथा रूपं यथा ककारेकारिति एतानाहत्य ईकारलकारिति उभयोः यथा ध्यानम् आगमशास्त्रे निर्दिष्टं तं मनसि निधाय मनसा एव एतेषां यत् आम्रेडनं भवति मनसा उच्चारः तत्र उच्चार मनसा उच्चार तत्र न भवति किन्तु उच्चारणस्थानानां ध्यानादिकं भवति तद्भवति मानस जपः इत्युक्तो योगमार्गप्रदर्शकः इदानीं तत्र स्मर्यते मन्त्रः भवति अहमर्थसारभूतात् मन्त्राः सर्वेऽपि मन्त्राः अहमर्थपर्यवसेयाः अहमर्थश्च भवति शास्त्राणाम् आगमस्य राथान्तितं रूपम् सर्वेषु शास्त्रेषु अहमर्थ एव तावत् प्रतिपाद्यम् प्रत्यक्ष अनुमान आगम तत्र प्रत्यक्षं व्यावृत्य चक्षुंसि निमील्य और प्रत्यक्ष करणेन्द्रियाणाम् अवैत करणेन्द्रिय संचारवान् भूत्वा तान् ततः प्रत्याहृत्य भवति प्रत्यक्षस्य व्यावर्तनम् अनुमानस्य सामग्र्याभावे अनुमानस्य तत्र गतिः नास्ति विपर्यय विकल्प और निद्रा एतेषामपि व्यावर्तने एतेषामपि यदि निरोधः क्रियते तदानीं केवलम् आगमः और स्मृतिवृत्ति इत्यनयोर्भवति संयोगः केवलं स्मृतिवृत्तिः जागर्ति मंत्रस्य आम्रेडनं भवति तो मंत्राम्रेडनं सर्व तत्र आगमस्य सारः भवति मंत्रः और स्मृतिर्भवति अन्य सर्वेषामेव वृत्तीनां व्यावर्तिनी और स्मृति इत्यस्मात् मंत्र संयोगेन
उत्तर तत् किं भवति क्षिप्त विक्षिप्त मूढ़ एकाग्र भूमिकां उल्लङ्घ्य साधकः निरुद्ध भूमिकाम् आरुहति। अत एव मानसो जप इत्युक्तः योगमार्ग प्रदर्शकः। अनेन योगमार्गस्य योगमार्गः प्रशस्यते। अथवा जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। जिज्ञासु योगमार्गस्य जिज्ञासुः तत्र योगानुष्ठान अनुष्ठाने निरतः तेन शब्दब्रह्मणः अर्थात् तद् उपरि अस्माभिरधीतं शब्दब्रह्म नाम न प्रपञ्च अस्मिन् प्रपञ्चसारे तव श्रुति किमासीत् श्रुति सम्पन्नैः शब्दब्रह्म इति कथ्यते। श्रुति सम्पन्नैः यैः वेदाध्ययनं कृतं साङ्गवेदाध्ययनं तत्र षडङ्गवेदाध्ययनं तदनन्तरं अक्षरग्रहणं पदार्थग्रहणं तदनन्तरं तात्पर्यग्रहणं विहितं तदनन्तरं ये वेदस्य आत्यन्तिके तात्पर्ये सुनिश्चिताः ब्रह्मनिष्ठाः सन्ति तेषां ते शब्दब्रह्माति वर्तते। यः केवलं योगम् इच्छति जीवशिवस्य परमशिवेन ऐक्यं इच्छति स शब्दब्रह्म ब्रह्माति वर्तते। तस्य कृते ये आगमादि प्रामाण्य नैरपेक्षेणैव स्वसंभूत्या स्वसंवेद्यत्वात् आत्मनः शम्भोः स्वसंविदाकारतया यद्वा स्वात्मा भेदेन अभ्युपगत्या तत्र प्रमाणस्य गतिः नास्ति। तर्हि वेदेषु तु लिखितं तत् न तत्र वाग्गच्छति न मनो न विद्मो न विजानीमो यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। अथवा वाचां निवृत्तिः वाक् क्वचिदस्याः परमं जगाम। वाक् वचोभिः अन्यपदार्थानां निरूपणं शक्यते। अहमर्थस्य निरूपणं तु वाचां संयमेनैव भवति। वाचं यच्च मनो यच्च ज्ञानेन्द्रियाणि च अनया रीत्या वागादीनाम् अन्योन्यस्मिन् प्रविलापने कृते सति भवति आत्मनः स्वात्मा भेदेन अभ्युपगमः। तो एवं भवति योगमार्ग प्रदर्शकः। एतावता अस्माभिः सिद्धनाथपादानां मते मानस जप एव योगमार्ग प्रदर्शकः। अत एव योगस्य चित्तं मन्त्रः इत्युक्तमासीत् आचार्य। चित्तं मन्त्रः चित्त एव मंत्रेण एकात्म्यं प्राप्तः शाक्तोपायम् अवलम्ब्य अभ्यासीनस्य चित्तं मंत्रमयं मंत्र एव चित्तं। तत्र अन्योन्य तत्र अविनाभाव चित्तमन्त्रयोरैक्यं भवति। मानसो जपः योगमार्ग प्रदर्शकः। योगेनैव योगः ज्ञातव्यः इत्यपि शास्त्रेषु लिखितम्। ये वचोभिः यत् योगविषये व्याख्यानादिकं भवति तेन सर्वं योगः किं भवति योगस्य किं स्वरूपम् इत्येव ज्ञातुं ज्ञापयितुं शक्यते। किन्तु योगः तत्र योगस्तु योग एव। तत्र योगस्य न भवति किमपि निरूपणं केनापि द्वारेण। व्याख्यानं तु पृथक् एव भवति। तत्र उक्तं योगस्य प्रथमं द्वारं वाङ्निरोधो प्रथमः द्वारः वाङ्निरोधो परिग्रहः। अपरिग्रहः अनात्मजातस्य यत्किमपि आत्मव्यतिरिक्तम् आत्मनि यत्किमपि अध्यारोपितं तद्व्यावृत्य तस्य व्यावर्तनं भवति अपरिग्रहः। वेदान्तिनां गृहे अपरिग्रहः अन्नवस्त्रादीनां ग्रहणाभावः अपरिग्रहः न मन्यते। गृह्णन्ति विषयादिविषयेन्द्रिय सन्निकर्षजन्य प्रतीत्यां मिथ्यात्व निश्चयदार्ढ्यं भवति अग्रहणम्। तत्र मिथ्यात्वनिश्चयदार्ढ्यं भवति अपरिग्रहः। एकस्तु परिग्रहः भवति विषया विनिवर्तन्ते निराहारस्य देहिनः रसबलजं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यः कर्मसु केनचित् प्रेरितः और तत्र निराहारस्य विषयेन्द्रिय तत्र विषयेन्द्रिय सन्निकर्षजन्य प्रतीतेरभावमात्रं तत्र न भवति रसानां वर्जनम्। आत्मनः अभोक्तृत्वानुसन्धानेन
तन्निवर्तते। अतएव वस्तुतः वैराग्यम आत्मनः सर्वात्मभूतस्य तेन त्यक्तेन भुञ्जीथाः मा घृतो कस्यचित् खनम्। तेन त्यक्तेन अर्थात् सर्वत्र ब्रह्मात्मैक्यबुद्ध्या किमपि आरोपिताकारे महत्त्वबुद्धिः नैवावशिष्यते। तत् अविद्या तत् कार्ययोः सम्पादने प्रवृत्तिरेव न भवति इत्येव अपरिग्रहः भवति ज्ञानिनाम्। अन्येषां तु भवत्येव अपरिग्रहः स्थैर्य जन्म कथन्ता इत्यादि। तत्र योगिभिः यावत् गृहीतव्यं ये दण्डकमण्डलु इति व्यतिरिक्तं शीतोपघातिनी कन्था दण्ड एकपरिग्रहः यते परमहंसस्य नादिकं तु विधीयते अस्य नाम अपरिग्रहः। तादृशः अपरिग्रहः अत्र नास्ति, नाभिप्रेतं, किन्तु अपरिग्रहः अत्र भवति आरोपिताकारस्य आभासस्य आभासे सत्यत्वबुद्धेः परित्या सत्यबुद्धिः न स्यात् इत्येव भवति अपरिग्रहः। योगमार्गप्रदर्शकः योग वाङ्निरोधो परिग्रहः। वाङ्निरोधः एव योगमार्गे योगमार्गं वाङ्निरोधेन योगमार्गः प्रशस्यते। वाङ्निरोधेन योगमार्गः प्रशस्यते। निगद इत्यनेन प्रागेव सहस्रं यदि वाजपेत इति भूतभीतानां सहस्रसङ्ख्यानिदानादयो गृह्यन्ते। भूतभीता अत्र भूतादीनाम् इति मन्ये नास्ति। भूतभीतानां पञ्चमहाभूततादात्म्येन ये सङ्कोचमापन्नाः ते भवन्ति भूतभीताः। तेभ्यः सहस्रं यदि वाजपेत एवं निगदेन जप्तं सहस्रं वा जप्तम् एव नार्थता एव इत्यर्थः। तद् केवलं माम्रेडनं भवति। अस्यैव नाम तन्त्रान्तरे शुष्कं जपः इति प्रोक्तम्। उपांशु जप्तं सहस्रं निगदं लक्षजप्तसमं भवति इति उपरि तारतम्यं कस्य जपस्य कीदृशं भवति फलं तत् उपरि प्रोक्तम्। इदानीं प्रकारम् अनुद्य इदानीं कस्मिन् देशे स्थित्वा जपस्य किं फलं भवति इति वक्ष्यते। यत्र वा कुत्रचित् देशे लिङ्गं वै पश्चिमामुखम् एकलिङ्ग यत्र एकलिङ्ग भवति यत्र एकादश तस्य परिसरे एकयोजनादि परिसरे यत्र अपरः लिङ्गः न भवति तादृशे लिङ्गे पश्चिमाभिमुखे और ये अस्य किं नाम नन्दिकेश्वरवर्जिते लिङ्गे तत्र स्थित्वा स्वयंभू बाणलिङ्ग इतरलिङ्गे वा तादृशे शिवालये स्थित्वा यदि एकलक्ष जपं कुर्यात् त्रैपुरीकृतविग्रह उपरि असकृत् व्याख्यातं ततो भवति देवेशी त्रैलोक्यक्षोभको नरः त्रैलोक्यम् उपांशु निजकरणगोचरः सिद्धिदायकः सुस्पष्टवचनोच्चारो वाचिकः सिद्धिदायकः। विधियज्ञात् जपो यज्ञो विशिष्टो दशभिर्गुणैः उपांशुः स्यात् सद्गुणः सहस्रो मानसंस्कृतः। यद्यपि अत्र मानस एकशतसहस्रीति दश दश गुणितम् उपांशु वैखरी इत्यादीनां फलभेदः फलं प्रोक्तं मानवे मनुस्मृत्यां, किन्तु आगमवचने तत्र मानसजपस्य उच्छ्रयार्थम् इतरेषां असत्कारः कृतः। उपांशु परे केषाञ्चित् मति तु अन्येन यद् वैखर्यां यद् उच्चारितं तत् निष्फलं भवति। अनेन विजपप्रकारः उपर्युक्तप्रकारेण एकां मणिं गुडिकाम् आदाय मन्त्रोच्चारणं कृत्वा अन्यमणिम् अनुपादानः। एका मणि आदीयते तदनन्तरं पुनः ओम नमः शिवाय पठ्यते, तदनन्तरं द्वितीया मणि परिवर्त्यते। यदि एका मणिः आदीयते परिवर्त्यते और पश्चात ओम नमः शिवाय इति जपं विना एव द्वितीया मणिः आकृष्यते तद् निष्फलं भवति। अतः जपे अत्यधिकम् अवधानापेक्षा। स्वयंभूवाणेतरलिङ्गानां मध्ये अन्यतमलिङ्गसन्निधौ जपेत। तत्रापि संध्यादि
सन्ध्यादिविधाने शिवालयेपि बहु अनन्तकोटिगुणितं भवति। देवालये, शिवालये, नद्यातीरे और तडागादौ तत्र उत्तरोत्तरं सन्ध्यावन्दनस्य फलं भवति। तद्वदिहा अपि योजनीयम्। यत्र वा कुत्रचित् देशे लिङ्गं वा पश्चिमामुखम्। अस्य व्याख्या अर्थरत्नावलीकार मते अस्मिन् शरीरे यत्र कुत्रचित् मूलाधारप्रदेशे पश्चिमामुखम्। तत्र हठयोगप्रदीपिकायाम् अस्माभिः अधीतं योगशास्त्रे मूलाधारे भवति स्वयंभूलिंगम, मणिपुरे भवति चललिंगम, आज्ञास्थाने भवति इतरलिंग बाणलिंगम और स्वयंभूलिंगम और सहस्रारी ज्योतिर्लिंगम। मूलाधारे स्थित्वा मणिपुरे स्थित्वा अत्र स्थित्वा नाम मणिपुरं तु शरीरे भवति। शरीरं मणिपुरे कथं स्थातुमिच्छति तत्र शरीरस्य स्थितिः न प्रोक्ता। दिव्य शरीरस्य येन शरीरेण जपादिकं क्रियते तस्य साधकस्य पुर्यष्टकाकारस्य तत्तत् स्थानेषु स्थितिर्भवति। अतएव यत्र कुत्र स्थितः यत्र कुत्रचित् देशे। तस्य अर्थान्तरः रत्नावलीकारेण अत्र बहु सूक्ष्मीक्षिकया यत्र कुत्र इत्यस्य अर्थः कृतं। बहिरन्तरभावेन द्विप्रकारः। बहिर्भावेन यस्मिन् देशे लिंग इति पश्चिमाभिमुखः वृषशून्यः पश्चिमाभिमुखः लिंगः भवति। एकलिंग तस्य एकलिंग इति नाम भवति। तस्य परितः 10 योजने अन्य कश्चित् देवालयः शिवलिंगं न भवितुमर्हति। अस्मिन् शरीरे द्वितीयः स्वशरीराभ्यन्तरे यत्र कुत्रचित् मूलाधारप्रदेशे पश्चिमाभिमुखं स्वयंभू ज्योतिः इत्यादि नाम सन्निधौ 1 लक्ष जपं कुर्यात्। तथा अस्मिन् देशे यत्र कुत्रचित् इत्यादि ग्रन्थार्थो बहिरन्तरभावेन द्विप्रकारः इति अर्थरत्नावलिका। अन्तस्थं मूलाधार हृदय भ्रूमध्येषु अत्र मूलाधार हृदय इत्यत्र कश्चित् तत्र प्रस्थानभेदः वर्तते। मतान्तरे स्वयंभू हृदयः तत्र बाणलिंगः स्वयंभू बाणलिंगः भवति मणिपूरके क्वचित् हृदये भवति। तत्र क्रमेण स्थित्वा तल्लिंगम् अपि लक्ष्यीकृत्य मानसं लक्ष्यं जपेत। तत्र लक्ष्य इति तन्त्रसारोक्तलक्ष्यः अपि अत्र शक्यते अस्यापि प्रसङ्गात्। किन्तु अत्र संख्यावाचकत्वात् लक्षत्रयम् अत्र नास्ति, नवलक्षम् अपि नास्ति। तो अत्र अतीव सूक्ष्मरहस्यपक्षे लक्ष्यं भविष्यति। लक्ष्यम् एव लक्ष्यम्। नाभि कंठ नासाग्र और नासातः द्वादशान्त तद्भवति लक्षत्रयम्। मंत्रस्य त्रिलक्षजपः तत्र माहेश्वराभिनवगुप्तेन न स्वीकृतम्। लक्ष्यम् एवमेव 5 लक्ष विषयेपि ऊहनीयम्, 9 लक्ष विषयेपि ऊहनीयम्। 9 लक्ष परिमितेन रुद्र इव जायते परः। तु कश्चित् मंत्रसंख्यया तस्य रुद्रत्वं यद् भगवत्या कृपया वरं भवेत्, किन्तु मंत्र आम्रेणनेनैव तस्य रुद्रत्वं न भविष्यति। यदि रुद्रलक्षं 9 लक्षसु 9 लक्षाणि भवन्ति तत्र 12 लक्षेषु सहस्रार् द्वादशान्त इति व्यावृत्य तत् 9 लक्षाणि भवन्ति। रंध्र द्वादशान्त और सप्तदशान्त भैरवविलं व्यावृत्य भ्रूमध्यपर्यन्तं ललाटपर्यन्तानि 9 लक्षाणि भवन्ति। एवं तेषु स्थानेषु चैतन्यम् एकाग्रतया तत्तत् स्थित्वा यदि मन्त्रजपं कुर्यात् तेन रुद्रेण ऐकात्म्यं भवति, रुद्रतादात्म्यं प्राप्नोति। रुद्र शिवतुल्यः जायते, रुद्रत्वं प्राप्नोति। नर्मदालिंगम स्वयं आविर्भूतं बाणाख्यलिंगम भक्त्या पूजितं। नर्मदालिंगस्य तटेपि जपादिकं कृते सति बहुगुणितं फलं भवति। जप्यं होमं कुर्यात्। तो ये जपस्य एवं जप्यं यथाशक्ति कृत्वादौ साधकोत्तमाः होमं कुर्यात् दशांशेन कुसुमैर्ब्रह्मवृक्षजैः।
यहस्य प्रसङ्गः आसीत् अस्मिन्नेव ग्रन्थे पूर्वं श्रीचक्रार्चनस्य द्विधं विधानं वर्तते। एकं तु पुरश्चरणं विधाय प्रतिदिनं श्रीचक्रार्चनं विधाय तावत् संख्यापरिमितं जपं कृत्वा यावत् तस्य 30 लक्षपरिमितं यावत् जपः न भवति तावत् एकासनं स्थित्वा व्रतान् परिपालयन् तस्य पुरश्चरणं समापयेत्। द्वितीयः पर्यायः यदि पुरश्चरणे सामर्थ्यं न स्यात् तावत् कालं यावत् दीर्घं यावत् जप्तुं न शक्नोति तर्हि प्रतिदिनं बाह्य यन्त्रादौ अर्चनां कृत्वा यद्वा स्वहृदये अर्चनां कृत्वा प्रत्यहम् 1,000 जपेनापि भवति। तत्तु प्रथमपूर्णाभिषेकानन्तरं द्वितीयपूर्णाभिषेकात् अर्वाक् पूर्वमेव एवं विहितम्। द्वितीयपूर्णाभिषेकानन्तरं तु प्रतिदिनं षष्टिसङ्ख्यं जपेत् मन्त्रं त्रिसन्ध्यं तद्दिन नित्ययापेतं षष्टिसङ्ख्यं जपेत् मन्त्रं। पूर्णाभिषिक्तेन द्विषु सन्ध्यासु षष्टिमात्रं जपः क्रियते। तस्य कृते बहु कर्मकाण्डनिष्परः न भवति। यावत् पूर्णाभिषेकः तावत्तु यथोक्तसंख्या प्रकारेण पुरश्चरणं क्रियते। तो यथो ही काम्य और नैमित्तिके काम्येषु विहितपुरश्चरणस्यैव अधिकारः। यः पुरश्चरणं न करोति केवलं बाह्यार्चनम् और अंतर्यागं कुर्वाणः प्रतिदिनं सहस्रजपं करोति तस्य काम्ये प्रतिषिद्धे वा अधिकारः न भवति। तेन केवलं मातुप्रसादनाय शिशुबुद्ध्या मातुप्रसादनाय किमपि कुर्वे इति मनसि निधाय एव जपादिकं करणीयम्। होमं कुर्यात् जपानन्तरं होमः। पञ्चाङ्गोपासना पक्षे भवति जपो होमः तर्पणं च मार्जनं विप्रभोजन। षडङ्गोपासनायां भवति जपो होमः तर्पणं च मार्जनं विप्रभोजनं दीपदानम्। एवं षडङ्गोपासना भवति। कुसुम्बकुसुमैर्वापि दशङ्कु ब्रह्मवृक्षजैः पलाश इत्यस्य ब्रह्मवृक्ष पलाश एव भवति। ब्रह्मवृक्ष जी ब्रह्मवृक्ष पलाशवृक्षे पलाशवृक्षस्य पलाशवृक्षजैः कुसुमैः होमं दशांश होमं कुर्यात्। कुसुम्भकुसुमैर्वापि कुसुम्भैः अशोकः जपा और किं भवति पाटलः रक्तवर्णपुष्पैर्वा त्रिमधु अक्तैः त्रिमधुभिः गुडशर्करा मधुः यद्वा शर्करा मधुः नारिकेल येभ्यः मिश्रितैः रक्तकुसुमैः होमं कुर्यात्। विघ्नौघघातकी अस्य होमेन किं भवति विघ्नानां समूहानां व्याघातः भवति। विघ्नानां विघ्नैरविघ्नीकृतः। सर्वकामप्रदा देवी भुक्तिमुक्तिफलप्रदा योनिकुंडे भगांकी वा वर्तुले चार्वार्धचंद्रके योनिकुंडे भगांकी वर्तुलाई भवति पत्र सदृशं वर्तुले अर्धचंद्रके तत्तत् कामना भेदेन होमं कुर्यात्। चिद्विकासेन वेद्यस्य चिद्विलासस्य तत्तया परामर्शो महाहोमः परिपूर्ण महाफलः। बाह्यहोमः अच्छा तत्र भवता कदाचित् एवं अस्य अनुसन्धितं स्यात् यत् आगमे त्रिस्रीणां बाह्यन्तराणां योगः ध्यानं क्रिया होमः तेषां पारमार्थिकं च रहस्यं सहैव भवति। वैदिकेः यत् क्रियते तत्र तस्य प्रक्रियायाः ज्ञानं स्यात् न वा स्यात् कर्म एव स्वयम् अदृष्टा पूर्वादिजनित्वा फलरूपेण स्वात्मानं परिणमति। किन्तु आगमिकैः तत्र प्राणायामादिभिः ध्यानादिभिः कुलाचार्यः शिष्येनपि अनुरूपं ध्यानादिकं क्रियते। तदनन्तरं तत्र होमः क्रियते। यत्र होमः तत्र केवलं वह्नोः आहुतिः न प्रास्यन्ते किन्तु सहैव चिद्विकास्येन वेद्यस्य
चिद्विलासस्य तत्तया परामर्शः। चिद्विकासः शिवाग्नौ शिवयोः वागेश्वरी और वागेश्वर अनयोः संसर्गेण चिदग्निः शिवाग्निः उत्पद्यते, अग्निः संस्क्रियते। तब यथा बहिरग्निः संस्क्रियते तथैव अभ्यन्तरे चिदग्निः अपि संस्क्रियते। तस्मिन् चिदग्नौ चिद्विलासः। चिद्विलासः चैत्यसङ्कोच एव चिद्विलासः। चैत्य जडसङ्कोचः भवति चिद्विलासः। तस्मिन् चिद्विकासेन वेद्यस्य तद्विलासस्य, वेद्यस्य अर्थात् अचितः विलासस्य तत्तया परामर्शः। तस्मिन् हुते सति चैतन्यं चितिमात्रम् अवशिष्यते और अचित नाम किमपि नावशिष्यते इति चिद्विकासेन वेद्यस्य तद्विलासस्य तत्तया परामर्शः। यत्किमपि वेद्यजातं यत्किमपि चैत्यजातं तत्सर्वं चिति प्रविलीनम् और चितिमात्रम् अवशिष्टम् इत्येव परामर्शः। अस्य परामर्शस्य महाहोमस्य परिपूर्ण महाफलम्। वेद्ये जाते वेद्यजाते कस्मिंश्चित् देशे परिचिन्नस्य तत्फलं तद्भवति तावद्मात्रे परिमितं फलं भवति। इदानीं सम्पूर्णं वेद्यजातं संविधि प्रविलीनं तदानीं परिपूर्णता नाम महाफलं भवति। अन्तःपूर्णं बहिःपूर्णं पूर्णकुम्भैवार्णवे अंतःशून्यं बहिःशून्यं पूर्णकुम्भैवाम्बरे भवति। प्रपंच निषेधमुखेन विधिमुखेन अंतःपूर्णं बहिःपूर्णं पूर्णकुम्भैवार्णवे ब्रह्मवृक्षपलाशः तदुद्भवे समितपुष्पादिभिः अस्य ऋषिवर्षिणीकारस्य मतं। त्रिमधुः शर्करा घृतं मधु। घृतम् अपि मधु इति त्रिमधु इत्यस्मिन् सम्मिलितम्। अघं पापम् यत्र कुत्सित आधार प्रदेशे हृदय कमलोपलक्षिते बाणवाचकं ज्योतिर्लिंगम समुल्लसति तत्र स्थित्वा। इदानीम् अर्थरत्नावली पठ्यते अस्माभिः। यथा यस्मिन् कस्मिंश्चित् प्रदेशे आधारे भ्रूमध्ये इतराख्यं ज्योतिः। पूर्वम् अस्य द्विप्रकारं भवति अभ्यन्तरे और यत्र कुत्रापि स्थितम् इति स्थानानि स्थानानि द्विप्रकाराणि सन्ति। एका बहिष्ठाः और अभ्यन्तरे षट्चक्रादिषु। तो तत्र यत्र कस्मिंश्चित् प्रदेशे आधारे भ्रूमध्ये इतराख्यं ज्योतिर्लिङ्गं तिष्ठति तत्र स्थित्वा इति पूर्ववत्। अथवा वैकल्पिकेन बाह्ये यत्र कुत्रचित् प्रदेशे स्वयंभूलिङ्गं पश्चिमायुक्तं तिष्ठति तथा बाणलिङ्गं स्थापितं तिष्ठति। इतरं पर्वतलिङ्गं वा। पर्वतलिङ्गं केदारे वर्तते। कौटः इति कथ्यते। पर्वतलिङ्गं भवति एकं सम्पूर्णं पर्वतखण्डं तस्य ये किं भवति बसीटङ्कादिभिः तस्य टङ्कणं कृत्वा यदि एकं बहु आकरं लिङ्गं निर्मीयते तस्य नाम पर्वतलिङ्गम्। यद्वा पर्वतलिङ्गं प्रसिद्धं शिवलिङ्गादौ एव होमगित्यस्मात् किञ्चित् उपरि गत्वा तत्र पर्वतशिखरस्य नाम एव शिवलिङ्गं वर्तते, तद्भवति पर्वतलिङ्गम्। पश्चिमाभिमुखं तिष्ठति नन्दिगणेशादिरहितस्थानं। बाणलिङ्गे एकलिङ्गेश्वरे नन्दी गणेश इत्यादीनां स्थानानि न भवन्ति। स्थानम् अन्विष्य रहितस्थानम् अन्विष्य प्राप्य तत्र स्थित्वा। यद्वा तस्मिन् शिवालये यत्र नन्दिः न स्यात् गणेशः नन्दीश्वरस्य सन्निकटं स्थित्वा जपं न कुर्यात्, गणेशस्य सन्निकटं स्थित्वा जपं न कुर्यात् इत्यादि आदि इति पदेन चण्ड इत्यादीनामपि ग्रहणं भवति, दिव्याः अपि ग्रहणं भवति। एतान् एभ्यः रहिते स्थाने शिवालय शिव क्षेत्रे क्वचित् निरापदस्थानम् येषां स्थानानि एभ्यः रहितं स्थानम् अन्विष्य तत्र स्थित्वा एकलक्षं जपेत्। तत्र पश्चिमाभि उत्तरषट्कनामग्रन्थे लिखितं पश्चिमाभिमुखं लिङ्गं योनिस्थं परिकीर्तितं स्वयंभूवाणलिङ्गं वा इतरं वापि सुब्रत। भगाङ्ग इति अश्वत्थपत्राकृति भगाङ्ग इति प्रोक्तम्। अश्वत्थपत्रसदृशं यत् अश्वत्थपत्रसदृशम् आसीत्
अश्वत्थपत्र सदृशं वेदी वेदी इत्यादि निर्माण प्रसंग वेदी निर्माणे अश्वत्थपत्र इत्यस्य प्रसङ्गः आगतः तत्र अस्य टिप्पण्यां अत्र लिखितम् अश्वत्थपत्र नवत्रिकोणकुण्डे वा चतुरश्रेष्ठपत्रके योनिकुण्डे भवेद्वाग्मी भगेचाकृष्टिरुत्तमा योनिकुण्डे अर्थात अश्वत्थपत्र सदृशे कुण्डे होमेन वाग्मी भवति वाग्पटुः भवति त्रिकोणे कुण्डे हुत्वा आकर्षणं भवति वर्तुले आढ्यः भवति अर्धचन्द्रे सर्वेषामेव लाभः वाग्मी अपि भवति आकर्षणम् अपि आकर्षणेपि समर्थः जायते और लक्ष्मी लक्ष्मी अपि प्राप्यते नवत्रिकोणकुण्डे तु खेचरत्वं प्रपद्यते नवत्रिकोण बहिः अष्टारं विलिख्य तस्य अभ्यन्तरे त्रिकोणं तस्मिन् अग्न्याधानं अग्निं संस्थाप्य तस्मिन् होमे कृते सति खेचरत्वं प्रपद्यते चतुरस्रे भवे शान्ते लक्ष्मी पुष्कलरोगता पद्माङ्की सर्वसम्पत्ति अचिरादेव जायते पद्मसदृशे कुण्डे होमेन सर्वविधा सम्पत्तिः झटिति एव सर्वविधा सम्पत्तिः जायते चक्रे अष्टकोणसु भवे अष्टकोणे चक्रे समीहितफलं भवेत् तत्र ये हव्यं किं स्यात् मल्लिका मालती जाति पुष्पैः मल्लिका पुष्पैः मालती पुष्पैः जाति पुष्प और आज्य परिप्लुतैः यदि होमं कुर्यात् तर्हि उतैर्भवति वागीषु मूकोऽपि परमेश्वरः मूकः अपि अतीव वाक्पटुः अर्थात ये किं भवति तस्य वाचि सरस्वती निवसति मूकोऽपि परमेश्वरी करवीरजपा पुष्प उपरि श्वेतवर्णाः सन्ति सर्वे जाति मल्लिका इत्यादीनि एभ्यः घृतप्लुतैः होमेन वाग्मी भवति सारस्वतप्राप्तिर्भवति करवीरजपा पुष्प इत्यादिभ्यः कामपुरुषार्थस्य प्राप्ति रक्तवर्णेभ्यः पुष्पेभ्यः त्रिकोणादि यन्त्रेषु होमे कृते सति किं भवति आकर्षते मंत्री स्वरभूपातालयोषितः चंद्रकस्तूरिका मिश्रं भूत्वा कुंकुमम् ईश्वर कुंकुमम् श्वेतवर्णं कुंकुमम् चंद्रकस्तूरिका चंद्रशकलं भवति कस्तूरी कर्पूर कस्तूरिका मिश्रितं कुंकुमेन यदि होम यदि जुहुयात् कुंकुमं यदि जुहुयात् तत्र कंदर्प सौभाग्याधिको भवेत् तत्र कंदर्प नाम सौभाग्यं भवति यत्किमपि मनीषि अप्रतिहत संकल्प कामनानाम् अक्लेशतः पूर्तिर्भवति तादृशस्य अनुष्ठातुः सौभाग्याधिको भवेत् सौभाग्याधिको भवेत् सर्वान् अपेक्ष्य ईदृशं सौभाग्यं भवति सौन्दर्यलहर्याम् एकः श्लोकः वर्तते रामचन्द्रमहाभागा सरस्वत्या लक्ष्म्या विधिहरसपत्नो विहरते रते पातिव्रत्यं शिथिरयति रम्येण बभूषा चिरञ्जीवन्नेवं क्षपितपशुपाशव्यतिकरः परानन्दाभिक्षुरसयति रसं तद्भजनम् हे भगवती यह त्वां तव भजनवान् अर्थात उक्तो प्रकारी यह ये केचन धन्याः तव भजनादिकं कुर्वन्ति भजनं कुर्वन्ति उपासनां कुर्वन्ति ते सरस्वत्याः लक्ष्म्या विधिहरसपत्नो विहरति ब्रह्मा अपि तं स्पर्धयति विष्णुश्च लक्ष्म्या तं विष्णोरधिकम् आढ्यः भवति ब्रह्माणम् अपेक्ष्य अधिकं सारस्वतः भवति रते पातिव्रत्यं शीतले यतो हि रतिः मदनादधिक सौन्दर्ये आधिक्यं न कस्यापि वर्तते रतेः पातिव्रत्यं शीतलय रम्येण वपुषा अतीव रमणीय कवनीयविले तस्य विग्रहः भवति रते पातिव्रत्यं शीतलेति रम्येण वपुषा चिरञ्जीवन्नेव एवं सति अपि येभ्यः विद्विष्टः कदाचित् तेभ्यः शप्ता अल्पायुः भवति विना
चिरञ्जीवन्नेव चिरञ्जीवी दीर्घायुत्तम अपि तस्य भवति चिरञ्जीवन्नेव क्षपित पशुपाशव्यतिकर यदि पशुपाशबद्धाः तो तर्हि अस्ति तर चिरजीविते का बाधा ये चिरं यावद् घृणालज्जा भयं शोकं जुगुप्सा चेति पंचमी जातिं कुलं च शीलं चेभ्यः पाशेभ्यः निबद्धः अपि चिरञ्जीवी किं न स्यात् तस्य दुःखमेव तावत् चिराय भवति नचिकेतसा किम् उक्तम् जी भावी जी जी स्वामी चरण। अति दीर्घे जीविते को रमेत तवैव वाह तव नृत्यगीते यमराजाय नचिकेता यमः नचिकेतसं प्रलोभयति एतान् तवैव वाह तव नृत्यगीते अतिजीवे दीर्घते अतिजीवे अतिदीर्घे जीविते को रमेत तत्र अतिदीर्घे जीविते को रमेत इति ये पशुपाशबद्धाः सन्ति तेषां विषये चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः चिरञ्जीवन्नपि स घृणालज्जा वयं शोकम् इत्यादिभिः निबद्धः खेदखिन्नः न जीवति क्षपितपशुपातव्यतिकरः तदनन्तरं परानन्दाविख्यं रसं तद्भजनम् एकस्मिन् श्लोके मनुष्यैः यत्किमपि धर्मार्थकाममोक्षेषु यत्किमपि जनानां मनसि वर्तते तद्भगवत्या भजनेन सम्पाद्यते इति अस्मिन् राद्धान्तितम् कथं सर्वमवद आचार्य सत्यम सत्य चम्पकं पाटलादीनि हुत्वासौ श्रियमाप्नुयात् शिखण्डमगरुं वापि कर्पूरं पुरसंयुतं पुरनाम पुर कर्पूर पुरसंयुतं गुग्गुलुः हुत्वा अमरपुरन्ध्रीणां देवी विक्षोभको भवेत् एभ्यः स भगवत्याः स पुण्यं विनैव शतक्रतुं तत्र शतक्रतुः अश्वमेध शतानाम् अनुष्ठानं विना एव अनुग्रहमात्रेण भगवती यस्मै कस्मैचित् स्व किं कृपा पात्रम् ऐन्द्रपदवीं प्रापयितुं शक्नोति यद् धर्मनिलयं प्रवदन्ति तज्ञा यज्ञादिकर्ममखिलं सकलं त्वयि अतएव भगवत्याः यत् अश्वमेधसहस्रादिभिः यत् पदं प्राप्यते तत्सर्वं भगवत्याः तथैव प्राप्ति प्रतिबद्धाः वेदान्तिनः ज्ञानमार्गानुसारी अनुसरतारः सन्ति केनचित् प्रज्ञामाद्येन यद्वा उपजीव्यादि अलाभेन यद्वा केनचित् विपर्यासबाहुल्येन ये अभिभूताः सन्ति तेषां कृते परदेवतोपासनया सदैव ब्रह्मभावाभिलाषः ब्रह्मसन् ब्रह्माप्येति इति तु लिखितं शास्त्रेषु किन्तु परदेवतोपासने सदैव ब्रह्मभावाभिलाषः यस्य अभिलाषा मात्रेण शुद्धवासनया एव ते ब्रह्मभावं प्राप्नुवन्ति श्रीखण्डमगरुं वापि कर्पूरं पुरसंयुक्त्वा अमरपुरन्ध्रीणां देवी अमरपुरन्ध्रीणां विक्षोभः तर्हि भविष्यति यदि स्वर्गं प्राप्स्यति भगवत्याः कृपया ते स्वर्गम् अपि प्रापयितुं शक्नुवन्ति तद् प्रसिद्धं त्रिशङ्कु इत्यादीनां प्रसङ्गे विश्वामित्रेण ऋषिणा तपसा त्रिशङ्कु इत्यस्य कृते अपरम् एव स्वर्गं निर्मितम् ये त्रिशङ्कुरिव अन्तराले तिष्ठ इति तत् त्रिशङ्कोः अन्तरालवर्तित्वं किञ्चित् स्थायित्वम् आसीत् यद्वा चिराय इदानीमपि अन्तराले स्थितः ऋषिविश्वामित्रः अपि भगवत्याः अतीव उपासकः आसीत् सिद्धः आसीत् तस्य अनुग्रहेण त्रिशङ्कुः स्वशरीरं स्वर्गं प्राप्त स्वशरीरे स्वर्गे न कोऽपि प्राप्तुं शक्नोति इति कृत्वा स्वर्गे नागनिवासिभ्यः सततः
बहिर्निक्षिप्तः ऋषिणा स्वसङ्कल्पेनैव नूतनं स्वर्गं निर्माय तत्र त्रिशङ्कुः स्थापितः। यदि त्रिशङ्कुः इदानीं केषाञ्चित् त्रिशङ्कुः इदानीमपि अन्तराले स्थितः लम्बायमानः। आचार्य भगवद्दृष्ट्यैव तत्र ज्ञेयं यथा भगवद्भिः उपादितं तथैव समीचीनम्। नो चेत् त्रिशङ्कुः अस्य मन्त्रस्य ऋषिः न भवितुमर्हति। अहं वृक्षस्थिरेरिवा इति मन्त्रस्य त्रिशङ्कुः ऋषिः वर्तते। त्रिशङ्कुः वस्तुतः स्वर्गं प्राप्तः। तस्य कृते विश्वामित्रेण नूतनं स्वर्गं निर्माय तत्र स्थितः। तत्र गत्वा सः पञ्चसैव अमरपुरन्ध्रीणाम् अमर स्वर्गनिर्कानां स तु विक्षोभगः अञ्जसैव भविष्यति। हुत्वा फलं त्रिमत्थत्वं फलं मांसं फलम् इति मतान्तरे फलानाम् एव भवति किम् खण्डानि त्रिमत्थत्वं कृत्वा स्मृत्वा महेश्वरीं खेचरो जायते देवी गत्वा नक्तं चतुर्पदे चतुष्पदे फलेन फलमांसेन मांसेन वा त्रिमद्भक्तेन मांसेन महेश्वरीं स्थित्वा चतुष्पथे गत्वा दधि मधु क्षीर मिश्रान् लाजान् हुत्वा न बाध्यते रोगी कालमृत्यु मयादिभिः इति अत्र अस्य निशाटनम् और मांसादीनां रात्रौ चतुष्पथे होमादीनां फलं प्रोक्तं। श्वः अध्यस्यामः कालजित् होमस्य नाम कालजित्। आसन्न मृत्युः अपि अनेन होमेन नश्यति। अस्य अग्रे कालो मृत्युर्यमो व्याधिस्तत्त्वं तत्त्वैक एव तु वृत्त्यन्तरविशेषेण पर्यायेण विधीयते। काला मृत्युः व्याधिः एतेषाम् उच्छेदाय यत् अस्य कश्चित् प्रयोगः वर्तते। अस्य किञ्चित् सर्वान्ते अस्य श्वः ग्रन्थः पूर्णताम् एष्यति। श्वः अस्य विचारः भविष्यति। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासिने। अच्छा जी, नारायण। विद्या स्वामी